प्रभूतं सुवर्णम्। माल्यपुरे रामदासः नाम सज्जनः निवसति स्म। तस्य उभौ पुत्रौ। कदाचित् तस्य पत्नी व्याधिं प्राप्य परलोकं श्रितवती। एतया विपत्या रामदासः दिग्भ्रान्तः। बालकौ एतौ पुत्रौ कथं पोषणीयौ इति तेन महती चिन्ता प्राप्ता। अन्ते सः निर्णीतवान् यत् एतौ मातुलग्रामे स्थापनीयौ इति। तस्य श्यालस्य ग्रामः दूरे आसीत्। तं ग्रामं प्रति निर्गमनात् पूर्वं सः सुवर्णनाणकानां ग्रन्थिं, पत्न्याः सुवर्णाभरणानि च धनपतिनामकाय दत्त्वा, मान्यवर, एतानि आभरणानि धनं च कानिचन दिनानि सुरक्षिततया स्थापनीयानि भवता इति। मम गृहे स्थापितानि आभरणादीनि सुरक्षिततया तिष्ठन्ति एव, अतः कापि चिन्ता मास्तु भवतः इति उक्तवान् धनपतिः। धनपतेः वचनानि मधुराणि, किन्तु तस्य व्यवहारः तु कपटतापूर्णः। केषाञ्चित् मासानाम् अनन्तरं रामदासः आभरणादीनि प्रतिप्राप्तुं यदा आगतः, तदा धनपतिः कृत्रिमाभरणाद्युपेतां पेटिकां दत्तवान्। रामदासः एतां वञ्चनां झटिति ज्ञातवान्, किन्तु धनिकस्य विरोधं कर्तुं तस्य धैर्यं सामर्थ्यं वा नासीत्। अतः सः श्यालगृहं गत्वा धनपतिना कृतं विश्वासघातं पुत्रौ उक्तवान्। अल्पे एव काले चिन्तारोगग्रस्तः सन् सः परलोकं श्रितवान् च। कानिचन वर्षाणि अतीतानि। रामदासस्य पुत्रौ योग्यं विद्याभ्यासं कृत्वा सुवर्णवाणिज्ये उद्युक्तौ जातौ। दैवम् अनुकूलकरम् आसीत्। अतः तौ अल्पे एव काले प्रभूतं धनं सम्पादितवन्तौ। किन्तु ताभ्यां धनपतेः विश्वासघातकतया न विस्मृता। अतः तौ माल्यपुरं प्रति प्रस्थितवन्तौ। तयोः ज्येष्ठः दीर्घं श्मश्रु सन्न्यासिवेषं च धृत्वा माल्यपुरात् बहिः जीर्णमन्दिरे वासम् आरब्धवान्। कनिष्ठः राजकुमारवेषं धृत्वा धनपतेः गृहस्य पुरतः स्थितं गृहं भाटकरूपेण स्वीकृत्य सेवकैः सह वासम् आरब्धवान्। सः तत्र वैभवोपेतजीवनं कुर्वन् प्रभूतं दानम् अपि करोति स्म। अल्पे एव काले धनपतेः अवधानम् आकृष्टं तेन। एषः कीदृशः विलक्षणः पुरुषः! बीजानि इव धनं सर्वेभ्यः वितरति खलु वयम्। यत् पटिकासु सुरक्षिततया स्थापनीयं तद्धनम् अयं जलम् इव व्ययीकरोति इति अचिन्तयत् धनपतिः। सः राजकुमारेण मिलित्वा तस्य प्रशंसां कृतवान्। राजकुमारः सुप्रीतः सन् तस्मै उपायनानि दत्तवान्। तयोः मैत्री स्थापिता अभवत्। एकदा रात्रौ राजकुमारः उच्चैः अघोषयत्, चोरः चोरः इति। प्रतिवेशिनः धावन्तः आगतवन्तः। राजकुमारः अवदत्, केचन चोराः मम शयनप्रकोष्ठं प्रविश्य सुवर्णैः पूर्णाः पेटिकाः अपहर्तुं प्रयत्नं कृतवन्तः। तावता जागरितः अहम् आक्रोशनं कृतवान्, चोराः पलायितवन्तः इति। यदा तत्रैव स्थितः धनपतिः अवदत्, राजकुमारवर्य, असुरक्षिते तस्मिन् गृहे भवतः वासः नायुक्तः। अहं भवतः सुहृत् अस्मि, अतः भवान् मम गृहे एव वसतु। सुरक्षाविषये तत्र न कापि चिन्ता इति। राजकुमारः एतं प्रस्तावम् अङ्गीकृतवान्। भारयुक्ताः सुवर्णपेटिकाः धनपतेः गृहं प्रति नीताः। राजकुमारस्य वासार्थं धनपतिः विशालं प्रकोष्ठं दत्तवान्। तत्रैव ताः पेटिकाः अपि स्थापिताः। अतिथेः वैभवोपेतं जीवनं धनपतौ आश्चर्यं जनयति स्म। एतस्य सम्पत्तिः कथञ्चित् मया स्वायत्तीकरणीया एव इति सः सङ्कल्पितवान्। एतदर्थम् उपायं सदा चिन्तयति स्म तदीयं मनः।
कदाचित् धनपतिः राजकुमारस्य सेवकानां द्वारा ज्ञातवान् यत् राजकुमारः अस्वस्थः अस्ति। अस्वास्थ्यकारणतः भोजनं सम्यक् न सेवते इति। एकदा राजकुमारः धनपतिम् आहूय मन्दस्वरेण उक्तवान्, मम स्वप्ने देवः प्रत्यक्षीभूय आदिष्टवान् यत् मदीया सम्पत्तिः ग्रामसीमायां स्थिते जीर्णमन्दिरे निवसते सन्न्यासिने दातव्या इति। किं भवान् तम् आनायितुं शक्नुयात् इति। धनपतिः श्रुतवान् आसीत् यत् जीर्णमन्दिरवासी सन्न्यासी प्रातः सायं च एकेन पादेन स्थित्वा तपः करोति। भक्ताः यद्यत् यच्छन्ति तत्सर्वं निर्धनेभ्यः ददाति इति। धनपतिः तस्य सन्न्यासिनः समीपं गत्वा विनयेन प्रार्थितवान् यत् आसन्नमरणस्य राजकुमारस्य अन्तिमा इच्छा पूरणीया इति। तस्य इच्छायाः पूरणे मम न कापि आपत्तिः। समस्या नाम मया सुवर्णस्य मूल्यं न ज्ञायते। अन्यच्च एतस्मिन् जीर्णे मन्दिरे सुवर्णस्य स्थापनम् उचितं न स्यात् इति उक्तवान् सन्न्यासी। तद्विषये अलं चिन्तया अहं सुवर्णस्य मूल्यं जानामि। आवश्यकतायाम् आपतितायाम् अहं सुवर्णविक्रयणे साहाय्यं करिष्यामि। सुवर्णरक्षणविषये अपि साहाय्यं करिष्यामि। तत् ममैव गृहे तिष्ठतु। भवान् अपि मम गृहे वसतु इति कृत्रिमविनयेन प्रार्थितवान् धनपतिः। सन्न्यासी एतां प्रस्तावम् अङ्गीकृत्य ततः प्रस्थितवान्। राजकुमारस्य सुवर्णसम्पत्तिः सङ्कोचेन एव स्वीकृता तेन। राजकुमारः आशीर्वादेन अनुगृहीतः चापि। आश्चर्यं नाम सन्न्यासिनः आशीर्वादबलात् राजकुमारः स्वस्थः जातः। सन्न्यासी सः च प्रतिदिनं रुचिकरम् आहारं सेवमानौ धनपतिगृहे वसतः स्म। धनव्ययः तु धनपतेः। केषाञ्चित् दिनानाम् अनन्तरं राजकुमारः प्रतिगमनं चिन्तितवान्। मया सह भवान् अपि आगच्छतु इति सन्न्यासिनम् उक्तवान् सः। सुवर्णविक्रयणव्यवस्थाम् अकृत्वा अहं भवता सह आगन्तुं कथं शक्नुयाम् इति अपृच्छत् सन्न्यासी। तदा धनपतिः अवदत्, सन्न्यासी भवान् सुवर्णमूल्यं विचार्य क्रेतारम् अन्विष्य व्यवहारं निर्वर्तयितुं महान्तं क्लेशम् अनुभवेत्। अतः यदि भवतः अनुज्ञा स्यात् तर्हि अहमेव तानि सुवर्णानि क्रीणीयाम् इति। भवान् श्रेष्ठः दयालुः भक्तः इति मन्दहासपूर्वकम् अवदत् सन्न्यासी। धनपतिः स्वस्य इष्टं सिद्धं मत्वा नितरां सन्तुष्टः। सुवर्णस्य वास्तविकं यत् मूल्यं तस्य दशमांशमात्रं सः सन्न्यासिने दत्तवान्। तदेव प्रभूतम् आसीत्। अतः धनदानानन्तरं धनपतेः गृहे किमपि धनं न अवशिष्टम्। प्रभूतलाभांशः मया प्राप्यते इति चिन्तयन् आसीत् धनपतिः। ततः घण्टाभ्यन्तरे सन्न्यासी राजकुमारश्च निर्गतवन्तौ। धनपतिः सुवर्णस्य एकं फलकं स्वीकृत्य सुवर्णकारसमीपं गतवान्। किम् एतत् सुवर्णं मत्वा भवता त्राणितम्? हः, काचकं किम्? मणिः कः इत्यपि न ज्ञायते भवता। हा हा। भवता एतत् अन्यतः क्रीतं चेत् नितरां वञ्चितः भवान् इति अवदत् सुवर्णकारः। इदानीं धनपति दिग्भ्रान्तः। समग्रां सम्पत्तिं व्ययीकृत्य यत् क्रीतं तत् कृत्रिमसुवर्णं। महती वञ्चना। सन्न्यासी राजकुमाराश्च तं लुण्ठितवन्तौ आस्ताम्। धनपतिः तस्मिन् एव दिने राजसमीपं गत्वा प्रवृत्तं सर्वं निवेदितवान्। राजा राजकुमारस्य सन्न्यासिनः च अन्वेषणार्थं भटान् प्रेषितवान्। तौ नगरे एव आस्ताम्। विना विरोधं तौ राजास्थानम् आगतवन्तौ। विचारणा आरब्धा। तदा राजकुमारः उक्तवान्, मया सुवर्णं न विक्रीतम्।
सन्न्यासी मम प्राणान् रक्षितवान् इत्यतः मया उपायनीकृतं तत् मम दानानन्तरं तत् सन्न्यासिनः जातम्। अतः एतस्मिन् व्यवहारे मम न कापि सम्बन्धः इति राजा राजकुमारस्य वचनं युक्तियुक्तम् अमन्यत। अहं धनपतिम् आदौ एव उक्तवान् आसं यत् मम दृष्ट्या सुवर्णशिलाखण्डयोः न कोऽपि भेदः इति। सुवर्णमूल्यं न ज्ञायते मया इत्यपि उक्तम् आसीत् मया। सुवर्णस्य कृत्रिमता अकृत्रिमता वापि मया न ज्ञायते। धनपतिः एव मूल्यनिश्चयं कृत्वा धनं दत्तवान्। तेन दत्तं धनं दरिद्रेभ्यः वितीर्णं मया इति उक्तवान् सन्न्यासी। राजा सन्न्यासिनः कथनम् अपि युक्तिसम्मतम् अभावयत्। अन्ते सः स्वस्य निर्णयम् आश्रावयत्। धनपतिवर्य, एतस्मिन् व्यवहारे अहं किमपि कर्तुं न शक्नोमि। विलक्षणः व्यवहारः एषः। दानरूपेण दत्तस्य वस्तुनः विषये राजकुमारे उत्तरदायित्वारोपणं न युक्तम्। भवता मूल्यं स्वयं निश्चितं, धनं च दत्तम् इत्यतः सन्न्यासी अपि दोषभाक् भवितुं न अर्हति यत्र। मूल्यनिश्चयात् क्रयणाच्च पूर्वं वस्तुनः परीक्षणं भवतः दायित्वम् आसीत्। तद्भवता नानिरूढम्। अतः दोषः भवतः एव। स्वदोषस्य फलं भवता एव वोढव्यम् इति। सन्न्यासी राजकुमार वेषधारिणौ तौ युवकौ राज्ञे कृतज्ञतां समर्प्य ततः निर्गतवन्तौ। कथा समाप्ता।